रामभद्रश्च रामचन्द्रश्च शाश्वतः। राजीवलोचनः श्रीमान् राजेन्द्रो रघुपुङ्गवः। जानकी वल्लभो जैत्रो जितामित्रो जनार्दनः। विश्वामित्रप्रियो दान्तः शरणत्राणतत्परः। वालिप्रमथनो वाग्मी सत्यवाक् सत्यविक्रमः। सत्यव्रतो व्रतधरः सदा हनुमदाश्रितः। कौसलेयः करध्वंसी विराधवधपण्डितः। विभीषणः परित्राता हरकोदण्डखण्डनः। सप्तसालप्रभेत्ता च दशग्रीवशिरोहरः। जामदग्न्यमहादर्।